उद्वेति सुभग इत्यस्य सूक्तस्य मैत्रावरुणिर्वसिष्ठ ऋषिः सूर्यो देवता त्रिष्टुप् छन्दः जपे विनियोगः। ॐ उद्वेति सुभगो विश्वचक्षाः साधारणः सूर्यो मानुषाणाम् चक्षुर्मित्रस्य वरुणस्य देवश्चर्मे वयः समविव्यक्तमांसि। उद्वेति प्रसवेता जनानां महान् केतुर्णवः सूर्यस्य समानं चक्रं पर्याविवृत्सन्नयेतशो वहाति धूर्षु युक्तः। विभ्राजमान उषसामुपस्थाद्रेभैरुदेत्यनुमद्यमानः। एष मे देवः साविता चच्छन्दयः समानं न प्रमिनाति धामा। दिवो रुक्म ऊरुचक्षा उदेति दूरे अर्थस्तरणिर्भ्राजमानः। नूनञ्जनाः सूर्येण प्रसूता अयन्नर्थानि कृणवन्नपांसि। उदुत्यदित्यस्य सूक्तस्य मैत्रावरुणिर्वसिष्ठ ऋषिः सूर्यो देवता प्रगाथश्छन्दः अन्त्यापुरवुष्णिक् जपे विनियोगः। ॐ उदुत्यद्दर्शतं वपुर्दिव एति प्रतिह्वरे यदे माशुर्वहाति देव एताशो विश्वस्मै चक्षासे अरम्। शीर्ष्णः शीर्ष्णो जगातस्तस्थुषस्पतिं समया विश्वमारजाः। सप्तस्वसारः सुविताय सूर्यं वहन्ति हरितो रथे। तच्चक्षुर्देवहितं शुक्रमुच्चरात्। पश्येम शरदः शतं जीवेम शरदः शतम्। ॐ शान्तिः शान्तिः शान्तिः। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपम् दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तिकोविदम् तं देवदेवं प्रणमामि सूर्यम् पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं ज्ञानघनं त्वगम्यम् त्रैलोक्यपूज्यं त्रिगुणात्मरूपम् समस्ततेजोमयदिव्यरूपम् पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं गूढमतिप्रबोधम् धर्मस्य वृद्धिं कुरुते जनानाम् यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं व्याधिविनाशदक्षम् यदृग्यजुस्सामसु सम्प्रगीतम् प्रकाशितं येन च भूर्भुवस्वः पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं सर्वजनैश्च पूजितम्। ज्योतिश्च कुर्यादिह मर्त्यलोके। यत्कालकालाद्यमनादिरूपम् पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् विष्णुचतुर्मुखाख्यम् यदक्षरम् पापहरम् जनानाम् यत्कालकल्पक्षयकारणम् च पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् विश्वसृजम् प्रसिद्धम् उत्पत्तिदक्षप्रलयप्रगल्भम् यस्मिन् जगत्संहरतेऽखिलम् च पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् सर्वगतस्य विष्णोः आत्मा परम् धाम विशुद्धतत्त्वम् सूक्ष्मान्तरैर्योगपथानुगम्यम् पुनातु माम् तत्सवितुर्वरेण्यम्। यन्मण्डलम् वेदविदोपगीतम् यद्योगिनां योगपथानुगम्यम् तत्सर्ववेद्यम् प्रणमामि सूर्यम् पुनातु माम् तत्सवितुर्वरेण्यम्। सूर्यमण्डलसुस्तोत्रम् यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम्।